नवरत्नमालिका स्तोत्ररत्नम्। हारनूपुरकिरीटकुण्डलविभूषितावयवशोभिनीं कारणे सवरमौलिकोटिपरिकल्प्यमानपदपीठिकां कालकालफणिपाशभानदनुरङ्कुशामरुणमेखलाम् फालभूतिलकलोचनां मनसि भावयामि परदेवताम्। गन्धसारघनसारचारुनवनागवल्ली रसवासिनीं सान्ध्यरागमधुराधराभरणसुन्दराननशुचिस्मिताम् मन्दरायतविलोचनाममलभालचन्द्रकृतशेखरीम् इन्दिरारमणसोदरीं मनसि भावयामि परदेवताम्। स्मेरचारुमुखमण्डलां विमलगण्डलम्भिमनकुण्डलां हारदामपरिशोभमानकुचभारभीरुतनुमध्यमां वीरगर्वहरनूपुरां विविधकारनीशवरपीठिकां मारवैरिसहचारिणीं मनसि भावयामि परदेवताम्। भूरिभारधरकुण्डलेन्द्रमणिबद्धभूवलयपीठिकां वारिरासिमणिमेखलावलयवह्निमण्डलशरीरिणीं वारिसारवकुण्डलां गगनशेखरीं च परमात्मिकां चारुचन्द्ररविलोचनां मनसि भावयामि परदेवताम्। कुण्डलत्रिविधकोण मण्डलविहरषड्दलसमुल्लसत् पुण्डरीकमुखभेदिनीं तरुणचण्डभानुतडिदुज्ज्वलां मण्डलेन्दुपरिवाहितामृततरङ्गिनीमरुणरूपिणीं मण्डलान्तमणिदीपिकां मनसि भावयामि परदेवताम्। वारनाननमयूरवाहमुखदाहवारणभयोदरां चारणातिसुरसुन्दरी चिकुरशेखरी कृतपदाम्बुजां कारणाधिपतिपञ्चकप्रकृतिकारणा प्रथममातृकां वारणान्तसुखपारणां मनसि भावयामि परदेवताम्। पद्मकान्तिपदपाणिपल्लवपयोधरानन सरोरुहां पद्मरागमणिमेखलावलयिनी विशोभितनितम्बिनीं पद्मसम्भव सदा शिवान्तमय पञ्चरत्नपदपीठिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवताम्। आगमा प्रणवपीठिकाममलवर्णमङ्गलशरीरिणीं आगमावयवशोभिनीमखिलभेदसारकृतशेखरीम् मूलमन्त्रमुखमण्डलां मुदितनादबिन्दुनवयौवनां मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवताम्। कालिकातिमिरकुन्तलान्तघनभृङ्गमङ्गलविराजिनीं चूलिकाशिखरमालिकावलयमल्लिकाशुरभिसौरभां कालिका मधुरगण्डमण्डलमनोहरानन सरोरुहां कालिकामखिलनायकीं मनसि भावयामि परदेवताम्। नित्यमेव नियमेन जल्पतां
नित्यमुक्तिफलदामभीष्टदां शङ्करेण रचितां सदा जपेत् నామరత్నమాలికాం. శ్రీమాత్రే నమః. అమ్మ కనకమహాలక్ష్మి అమ్మవారికి నిమ్మకాయల మాలలతో గుచ్చిన అలంకారం. ప్లీజ్ డూ సబ్స్క్రైబ్, షేర్, లైక్.